चतुर्विध पुरुषार्थ सिद्ध्यर्थं गृहजन्मने जन्मान्तरेषु सुखेन पुण्यफल वाप्त्यर्थं ये ये ग्रह अधिष्ठान दोष विमुक्त्यर्थं ये ये ग्रह शुभस्थान फल वाप्त्यर्थं वर्तमान वर्तिष्यमान सूचितागामे सर्वारिष्ट परिहार द्वारा आयुष्याभि उत्यर्थं मम गृहे महालक्ष्मी स्थिरनिवास सिद्ध्यर्थं वृत्ति व्यापार वाणिज्य व्यवसाय उद्योग अभिवृद्ध्यर्थम् अस्मिन् ग्रामे सदानां ब्राह्मणादीनां तेषां भक्तजनानां च व्याधिकारा दुर्भिक्षानादुष्टराजपादादि सर्वोपद्रवशान्त्यर्थं श्रीभूसमेत श्रीवेङ्कटेश्वर स्वामी देवता सन्निधौ कार्तिकमासे श्रीरमासे सत्यनारायण स्वामी देवता पूजां गत्वेन तदा दोषत्यर्थं वित्यर्थं शान्त्यर्थम् अभ्युदयार्थं च महाजनस्य आदौ निर्विघ्नपरिसमाप्त्यर्थं श्री महागणाधिपति पूजां करिष्ये अंदरो कोड़ा श्री महागणाधिपति पूजां करिष्ये कलशे गंधपुष्पार्चनेभ्यस्य మీ కలశగా 3 బొట్లు పెట్టుకోండమ్మా పంచపాత్రకి కలశే గంధపుష్పార్చనేభ్యस्य ఎన్నంగది కలశే గంధపుష్పార్చనేభ్యस्य తర్వాత